चोदयन्तमथ गन्तुमादरात् तत्र धर्मजमजं प्रणम्य सः सौख्यतीर्थकविलोकनायको वेदनायकपुरःसरो ययौ आश्रमान्तरमवाप्य कृष्णतः श्राव्यमेष सकलं च शुश्रुवान् चित्तवृत्तिमनुवृत्तिमान् गुरोः साध्ववेत्यगमनोन्मुखोऽभवत् मन्दहासमृदुसुन्दराननं वन्दनीयमभिवन्द्य सत्पतिं प्राज्ञमौलिमणिरभ्यनुज्ञया तस्य तावदगमन्महामतिः तस्य वल्लभतमासवासभूः मानसात् पृथुलमानसस्य नो नात्यजत् क्षणमपि ह्यसाविदं नैष नाथ विरहीततोऽभवत् वीरदृष्टिकृतसिंहविभ्रमः शान्तदृष्टिकृतशान्तसम्मदः तत्र तत्र पथिपथ्य विभ्रमः पर्वतादवततार सर्वधीः वानरेन्द्र इव तीर्णवारिधिः वासुदेव इव रत्नराजवान् भीमसेन इव सूनवर्यहृत् निर्वृतिं स्वजनमानिनायसः अग्निशर्म मुखपञ्चशैर्द्विजैः अन्नमाहृतमलं पृथक् समं कृष्णमाददयमित्यविस्मयः कृष्णमत्तुमलमेष हि क्षये व्यासदेवहृदयाति वल्लभं वासुदेवमगणेय सद्गुणं साधयत् सकलदोषवर्जितं ज्ञानभक्तिदमनन्तसौख्यदम् उक्तमुक्तमभिधेयमुत्तमं वेदवाक्यमनुवादयन्मुहुः व्यञ्जयत् स्मृतिवचोभिरञ्जसा तस्य चार्थमतियुक्तयुक्तिमत् बालसङ्घमपि बोधयद्भृशं दुर्निरूपवचनं च पण्डितैः अप्रमेयहृदयं प्रसादवत् सौम्यकान्ति च विपक्षभीषणम् अस्तदूषणमवन्ध्यभाषणं लक्षितं सकललक्षणैः समं माननीयमपि नाकिनायकैः रूपमन्यदिव धन्यमात्मनः एकविंशतिकुभाष्यदूषकं ब्रह्मसूत्रगणभाष्यमद्भुतम् अप्यदूष्यमतनोदनन्तधीः भूतभावि भवदात्मभिः क्वचित् गाङ्गमङ्गलतरङ्गभङ्गद प्रान्तसुश्रीहरिवेश्मकृत्समः यद्गतैकतमवर्णलेखकः सत्यतीर्थ इह भाष्यमालिखत् तत्र देवमभिवन्द्य यातवान् स्वामिनो वचनगौरवादृतं सानुगो विविधभूरतीत्य गोदावरीतटमगादलेशधीः प्राज्ञवित्तमयमाप्तुमागतैः पण्डितैर्द्विनवशाखिभिः श्रुतीः प्रस्तुता अभिदधौ परीक्षकैः षट् च तत्र समयान खण्डयत् ते पृथक् पृथगमुं स्वशाखया दर्शनेन च परीक्ष्य निर्जिताः सर्ववित्त्वमसि मुख्यतः कवे नास्ति ते सदृश इत्यथा ब्रुवन् यस्त्रयी सकलपक्षशिक्षकः तत्र संसदि वरिष्ठसम्मतः शोभनोपपदभट्टनामकः पूर्णसङ्ख्यमनमन्मुहुर्मुदा यस्तु तार्किकशिखामणिः सुधीः वर्तमानसमयान् निराकरोत् वेदभारतपुराणनिष्ठितो भाष्यमेतदशृणोत्समध्वतः नापरेषु रतिमाययौ क्वचित् भाष्यमद्भुतमिदं स शुश्रुवान् नारविन्दमकरन्दमाप्तवान् अच्छपिच्छ इव वाञ्छतीतरत् तत्र तत्र ससुभासुभासुरो नन्दतीर्थसमयोक्तयुक्तिभिः वादिनो विशकलय्यतान् समाक्रम्य वाचमुचितामुदाहरत्
चूर्णकृद्विविध शङ्ख चूर्णकः चूर्णनाय बहुधाप्यशक्नुवान् अत्यजद्विफलधिः प्रदक्षिणा वर्तवारिजमनर्घ्यमप्यहो अप्रमेयमतिशास्त्रमीदृशं यस्त्यजत्युपनतं सुदुर्लभं तस्य तुल्यमतिरेष दुर्जनो नाथवास्य सदृशोऽस्ति नीचधीः कोऽपि तं गुणविशेषविच्च विक्रीय भूरिधनमाप पूरुषः न ह्यनर्घगुणमूल्यमाप्यते भाग्यदैवमिह योग्यतानुगम् व्यक्तमुन्नतिमितोऽप्ययं जनः तस्य यन्न लभतेऽखिलं फलं स्तोकमानसतया ततो वृजेत् तस्य हन्त पुरुषस्य तुल्यताम् क्रीतवान् नरपतिर्महादरं सादरं पुनरुदारचेष्टितः अर्चयन् सततमापसम्पदो यानतावचनचित्तगोचराः शास्त्रकल्पकतरोरमुष्यकः प्राप्नुयात् सकलमप्यहो फलम् यस्तमुत्तमगुणं विडम्बयेत् इत्युदीर्य स जनान् रञ्जयत् नीदृशैः कविभिरेव केवलं हन्त पूज्य चरणोऽभ्यपूज्यत शर्वशक्रगुरुपूर्वदैवतैः अप्यलं सुसमयोद्गमोत्सवे निम्नभूरि वसतिः प्रजावृजन् वारिदर्तुरशनैरपूरिसः प्राज्यतापहर दर्शनाम्बुना तुङ्गदेशमिव दुर्जनं तु नो कर्मभिः सकललोककौतुकैः मानितः पथि जनैः समागतः सन्ननाम शिवनाम कीर्तनं राजतासनपुरे विराजितम् अच्युत प्रमतिरच्युत प्रियं तं दश प्रमतिमागतं तदा वन्दमानमवलोक्य यां मुदं प्राप्तवांस्तदवधिर्न विद्यते प्रीतिमार्ययतिरुत्तमां पुरा प्रेषिता प्रतिमभाष्य दृग्ययौ अप्यतोऽतिशयिनीं शुचिस्मितं तं विलोक्य सुचिराद्यदृक्षितम् पूर्णदृष्टिजलधेर्गृहीतवान् भाष्य संज्ञममृतं सुखावहं चित्रमेशयतिराड्घनाघनो ग्राहयंश्च मनुजान्मुमोचनो सानुनीतिरथ नीतिमानयं भाष्य सद्गुणगणान् वर्णयत् शोभनाय गुरवे स्वभावतः कालतः कुमतलीन बुद्धये उक्तिभिस्तमसकृत् सुयुक्तिभिः बोधयन् बहुलधिः प्रसङ्गतः स्थेयसोऽभिषगिवास्य हृद्गतं मूलदोषमरुचेर चिन्तयत् दक्षपक्षविहृतेन ताडयन् भीषयन् समधिकस्वरश्रिया हंसराट्कलिमलं निराकरोत् एकदृष्टिमिव मानसाद्गुरोः निष्कलङ्कमिव चन्द्रमण्डलं पुण्डरीकमिव फुल्लतां गतं वारिशारदमिव प्रसादवत् चित्तमच्युतमतेर्भृशं बभौ आननन्द सहि मध्वशास्त्रमाकर्णयन् कुसुमयाग्रही पुरा मोहपीतलवणोदको मुहुः प्राक्पिपासुरमृतं पिबन्निव विस्तृतान्तरवियत्पदौ व्यति आस्यतां सुसमय प्रकाशनात् तौ व्यथा विधुरवि अहो अहो रात्रमप्युरुतमो नृमोहकम् सज्जनान् सह महादरेण नृन् पापिनां प्रकृतितो प्रियाकृति दारुणाघगण दारणं स्म स ग्राहयत्यपि सुदर्शनद्वयम् नन्वनन्य शरणात्मनां सतां सिद्धि विघ्नमुख दोष भेषजम् ऐच्छदच्छलदयोदयादयं रूप्यपीठपुरगः कदाचन गोपिका प्रणयिन श्रियः पतेः आकृतिं दशमतिशिलामयी शिष्यकैस्त्रिचतुरैर्जलाशये शोधयन्निह ततो व्यगाहयत्
स्पर्शनात् भगवतोऽति पावनात् सन्निधानपदतां गतां हरेः त्रिंशदुद्यत नरैः सुदुर्धरां लीलया नयति मामसौ मठम् मन्दहासमृदु सुन्दराननं नन्दनन्दनमतीन्द्रियाकृतिं सुन्दरं स इह सन्न्यधापयत् वन्द्यमाकृति शुचिप्रतिष्ठया मानिनोऽपि हि वशीचकारयो दैवतप्रतिभयात्मनः खलः यायजूकगुणमात्मनः स्मरन् योजराघटितगोत्र उच्यते आत्मनः प्रियतमक्रतोरमुं पापपूरुषमवेक्ष्य घातुकं तं निरस्य जनमप्यथाहितं सर्वभूधरसमर्थपूर्वकम् विश्वविस्मयकरस्वतेजसा वन्द्यमानचरणः पुनर्जनैः चित्रदिग्विजयकीर्त्य कीर्तिमान् मोदयन्ननुदिनं निजाः प्रजाः वासुदेवदयितो महिष्टधीः वासुदेवमथ साध्वयाजयत् धर्मसूनुमिव धार्मिकं पुरा भीममूर्तिरयमेव भूसुरम् याज्यया समुचितानुवाक्यया सप्रवर्ग्य विभवैरभीष्टवैः विश्ववेत्तुरनुजोत्र होतृतां प्राप्य दैवत ततीरतोषयत् सप्रयुज्य निशिता निशातधीः वैश्वदेव वरशास्त्रसन्ततिः राक्षसासुर निरासकृत्सुरान् वीरवर्य इव भागमापयत् वायुनात्रिरपि पूर्वपायिना सर्वदैवतजितातरस्विना योपरोक्षवपुषाप्यपेक्षितः कोत्र वर्णयति तं महाक्रतुम् ब्रह्मवेदन निविष्टचेतसां कर्म तत्र करणान्तरं भवेत् ज्ञापयन्निति परात्मवेदकः कर्म धर्ममपि सह्यचीकरत् यानि यानि चरितानि यानि यानीरितानि च मनोहराण्यहो तानि तानि च वितान चेतसो विश्वविस्मयकराणि भान्तिः सरस्वतीर्वृत्तिकरी शरीरिणाम् अतीत्य बह्वीः समतीतगोत्रकः पुरेव कृष्णप्रियमापदश्रमम् पृथुः प्रबोधः पुनरुत्तमाश्रमम् सह भोगमनन्यलभ्यमस्मै हनुमद्रूपवते ददौ पुराहि अनवेक्ष्य परं स्वभीष्टकर्त्रे प्रतिदातुं हरिरैधयत्तमेव प्रणम्य गुरुमादरादथ नियोगतो योग्यतः स तस्य जगतां हितं विदधतो गतः सानुगः महिष्ठहृदयो महामहिम सिन्धुरानन्दतो निजैरभिगतो नमद्रजत पीठवासं हरिम् इति श्रीमत्कविकुलतिलक त्रिविक्रम पंडिताचार्य सुत श्रीनारायण पंडिताचार्य विरचिते श्रीसुमध्व विजये महाकाव्ये आनन्दाङ्के नवमः सर्गः।